ओम वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम। धन्यवादः महोदय। अस्तु, गतकक्षायां वयं रघुवंशस्य श्लोकद्वयं दृष्टवन्तः। तस्य विषये प्रश्नाः सन्देहाः सन्ति वा? अस्तु, तत्र एकः प्रश्नः आसीत् कक्षायां सप्तमी तत्पुरुषस्य विषये। विचारे मूढः कथम् आगच्छति इति। यदि वयं पुस्तके उदाहरणानि पश्यामः चेत् केवलं निपुणः उत्तीर्णः एतत् विषयाणाम् एव न नेगेटिव् इत्यस्मिन् विषये अपि अस्ति। उदाहरणार्थं पुस्तके अस्ति अक्षेषु धूर्तः अक्षधूर्तः इति। So it need not be only positive thing. So any qualifier with a saptami vibhakti, that is how I understood it. Atah विचारे मूढः इति भवितुम् अर्हति। अस्तु। कार्ये चपलः अपि अस्ति महोदय। कुत्र चपलः? कार्ये चपलः। कार्ये चपलः। कार्ये चपलः। कार्ये कुशलः, कार्ये चपलः। चपलः। अस्तु, सत्यं। चपलबुद्धि। अस्तु, अग्रे वयम् अद्यापि श्लोकद्वयं अधीतुं प्रयत्नं कुर्मः। गतकक्षायां वयं कुत्र स्थगितवन्तः? कोऽपि स्मरति वा? एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहु हातुमिच्छन् विचारमूढः प्रतिभासि मे त्वं। सिंहः दिलीपम् उक्तवान्, भवान् यौवनः अस्ति, सुन्दरः अस्ति, भवतः सार्वभौमत्वम् अस्ति, अतः निम्नकारणैः सर्वं त्यागं कर्तुं भवतः इच्छा अस्ति। सा इच्छा मूर्खत्वमेव मह्यं दृश्यते, मम दृश्यसे इति वदति। तदनन्तरं किं भवति इति इदानीं पश्यामः। रोहिणी महोदय, भवती पठितुम् इच्छति वा? नमस्ते महोदय। नमस्ते। प्रयत्नं करोमि महोदय। अस्तु, सर्वदा प्रयत्नमेव करोमि। सत्यं सत्यं, परन्तु एकं चिन्तयतु, यदा वयं कालिदासस्य श्लोकानाम् अध्ययनम् आरब्धवन्तः कमलं कक्षायाः प्रारम्भे, तस्मिन् समये मम मनसि किञ्चित् भयम् आसीत्। श्लोकाः कठिनाः इति मम मनसि
तस्मिन् समये अस्ति आसीत् इदानीं किञ्चित् सुलभम् इति दृश्यते हम्म, हा, दृश्यते वा आम् आम् महोदय हा, भूतानुकम्पा तव चेदियं गौरेका भवत्स्वस्तिमती त्वदन्ते जीवन पुनः शश्वदल् अप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि हा। एतत् पदं पुनः पठतु भवेत् स्वस्तिमती भवेत् स्वस्तिमती भवेत् स्वस्तिमती हा एतत् पदं शश्वत् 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 पल्पवेभ्य नो प्लवेभ्य हा, शश्वत् उप शश्वत् हा, शश्वत् उपले उपलेभ्यः उपलवेभ्य उपलवे उपप्लवेभ्यः उपप्लवेभ्यः वा षष् आम् आम् शश्वत् शश्वत् उपप्लवेभ्यः प्लवेभ्यः आम् पश्यामः अग्रे पश्यामः तस्य अर्थः कः इति सम्पूर्णं श्लोकम् एकवारं पुनः पठतु भूतानुकम्पा तव चेतियं गौरिका भवेत् स्वस्तिमती त्वदन्ते जीवन पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि भूतानुकंपा तव चेदियं गौरेका भवेत् स्वस्तिमती त्वदन्ते जीवन पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि इति शश्वत् उपप्लवेभ्यः उपप्लवेभ्यः अत्र सिंहः इतः पूर्वं किम् उक्तवान् भवान् यवनः अस्ति अतः किमर्थं सर्वं त्यागं करोति इति तदनन्तरं एतत् वाक्यं पुनः सिंहः वदति किं वदति भूतानुकम्पा तव भूतानुकम्पा चेत् भूतानुकंपा इत्युक्ते प्राणिनां कृते भूतेभ्यः दया यदि भवतः भूतेभ्यः इत्युक्ते प्राणिभ्यः दया अस्ति चेत् गौरेका इत्युक्ते गौः एका वा गौः एका ओके गौः एका भवेत् स्वस्तिमती स्वस्तिमती इत्युक्ते स्वस्ति भवेत् स्वस्ति भवेत् त्वदन्ते तव तव अनन्तरं यदि भवतः प्राणिनां कृते दया अस्ति चेत् केवलं एषा धेनुः एव जीवति तस्याः रक्षणं भवति
भवान् वदति अहं मम हननं करोतु, धेनुं त्यजतु इति। अस्तु, एवमेव यदि अहं करोमि चेत् भवतः मरणानन्तरं केवलं एषा धेनुः एव रक्षिता भवति। जीवन पुनः, परन्तु जीवन पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि। प्रजानाथ अत्र संबोधनम् अस्ति। दिलीपं हे प्रजानाथ इति संबोधनं करोति। पासि, पासि इत्युक्ते जानाति वा कोऽपि? पातु वयं जानीमः किल। आं पातु पातु इत्युक्ते रक्षतु रक्षतु। पासि मध्यमपुरुष एकवचनं। त्वं रक्षसि, आ, पिता एव त्वं रक्षसि। कान् रक्षसि? प्रजाः रक्षसि, जनान् रक्षसि। कदा रक्षसि? किं करणेन रक्षसि? जीवन पुनः, यदि भवान् जीवति इत्युक्ते अहं धेनुं खादामि, त्वं त्यजामि, तदा भवान् जीवति। यदि भवान् जीवति चेत् जनानां रक्षणं भवति। तस्य राज्ये यः कोऽपि जनाः सन्ति तेषां रक्षणं कर्तुं भवान् शक्नोषि इति वदति। अवगतम्? आम् सर्वे सर्वेभ्यः अवगतं वा? सामान्यार्थं पठतु। भूत भूत नो सारी हे राजन्, यदि कारुण्यं प्रदर्शयति चेत् त्वं मरणं प्राप्नोषि। अपि च केवलं एषा धेनुः एव रक्षिता भवति। परन्तु यदि त्वं जीवसि तदा बहूनां प्रजानां त्वं रक्षणं कर्तुं शक्नोति। अवगतम्? आम् अत्र शक्नोषि त्वम् अस्ति किल? आम् इति। नोषि शक्नोषि। अहं शुद्धिं करोमि। पदविच्छेदं करोतु। भूत भूत वा भूताः वा महोदय? भूत अनुकंपा। भूत अनुकंपा तव चेत् इयं गौः एका भवेत् स्वस्तिमती। Then त्वत् अन्ते वा उत्तमं। त्वत् अन्ते त्वत् अन्ते जीवः जीवः वा जीव जीवन जीवन पुनः जीवन पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पिता इव पासि। उत्तमं। पिता इव पासि। भूत अनुकंपा तव चेत् गौः एका भवेत् स्वस्तिमती त्वत् अन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पिता इव पासि। सन्धिविच्छेदं करोतु। भूत अनुकंपा सवर्णदीर्घ सन्ति। चेतियं जष्टुं किल जष्टुं and anuswara sandhi also there. गौः एका
विसर्गसन्धि कीदृशः विसर्गसन्धिः? रेफादेशः रेफादेशः भवेत् and there I don't think they don't have a sandhi भवेत् श्रीमती and then त्वत् ante there also जष्ट्रम् जीवन पुनः नो then सश्वत् उपप्लवेभ्यः again जष्ट्रम् प्रजाः प्रजानत पिता इव गुणः सन्ति उत्तमम्। भूत अनुकंपा सवर्ण दीर्घ संधि चेत्यम जष्ट्वम् अत्रापि त्वदन्ते त्वत्तन्ते जष्ट्वम् शश्वत् उपप्लवेभ्यः शश्वत् उपप्लवेभ्यः अत्रापि जष्ट्वम् अस्ति। गौरेका गौ एका रेफादेशः पिता एव पितेव गुणसन्धिः। भूतानुकंपा भूत अकारान्त पुल्लिंग न भूतानुकंपा एव पदम्। भूतानुकंपा आकारान्त स्त्रीलिंगं आकारान्त स्त्रीलिंग प्रथम एकवचनं तव अर्थः कः? भूतानुकंपा भूता भूतरक्षणं नो भूतेभ्यः दया दया ओके मनसि भूतेभ्यः दया अस्ति चेत् भूतानुकंपा इति तस्य अर्थः। प्राणिदया प्राणिकरुणा प्राणिनां कृते दया प्राणिनां कृते करुणा एव। तव युष्मत् शब्द षष्ठी एकवचनं कस्य विषये अस्ति? तव दट् इस् दिलीपः सत्यं दिलीपस्य। चेत् अव्ययम् इयं मकारान्त स्त्रीलिंग इदं शब्द प्रथम विभक्ति एकवचनम्। अर्थः कः अत्र इयम् इत्युक्ते? इयम् इस् धेनुः नन्दिनी नन्दिनी गौः गोशब्द द्वितीय एकवचनं न प्रथम एव इयं गौः एका इयं गौः सत्यम् ओकार क्षम्यतां एका स्त्रीलिंग प्रथम विभक्ति किन्तु आकारान्त एव आकारान्त वा आमाम् आकारान्त स्त्रीलिंग एका एव अत्र गौः इति ओकारान्त स्त्रीलिंग गोशब्दः भवेत् विधिलिंग प्रथम पुरुष एकवचनं स्वस्तिमती एक भवेत् तस्य धातुः कः? भूधातु भूधातुः अर्थः कः?
That, if you desire something, the wish something there, I don't. चिन्ता नास्ति। कोऽपि स्मरति वा भवेत् यस्य संस्कृते अर्थः कः इति? स्यात् स्यात् That. प्रायः स्यात् इत्यादि। स्वस्तिमति Swastimati. Swastimati Swapnameva. Pratama Ekavachana. Yes, Srilinga. Ekaranta Srilinga. Swastimati Swabdaha. Pratama Ekavachanam. अर्थः Swastimat. Swastimat is Sukena. Rakshanam here. सत्यं सत्यं कुशलिनी Kusalini. सुखवती रक्षिता एतत् सर्वं वक्तुं शक्नुमः। Swadante. Swadanta Saptameva. Saptami Ekavachana. Jeevan. अर्थमपि Artham Tasyante तव मरणेन what yes Tava Maranena Jeevan Jeevat Shabdam Jeevat Shabdam Pullinga Pratama Ekavachanam, that is Shatru. Shatru Pratama. Jeevan if ityukte stay alive, that is how do you express that? Samskrita चिन्ता नास्ति, प्रयत्नं करोतु। जीवन चिन्ता नास्ति। अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? जीवन तस्य अर्थः संस्कृते आयुः आयुः न, आयुः इत्युक्ते वयः। जीवनं शत्रुप्रत्यये अस्ति। अस्तु, प्राणान् धारयन् इति एकः अर्थः। धारयन् अत्रापि शत्रुप्रत्यये अस्ति। जीविति धातुः तस्य शत्रुप्रत्ययः। पुनः is अव्ययम् अर्थः भूयः भूयः Sashwat it is अव्ययम् महोदय। सत्यं। Sashwat it is the same as Sashwat. सत्यं, चिरकालं, नित्यं, सनातनं, सकालं। उपप्लवेभ्यः
उप उपप्लवेभ्यः उपप्लवशब्दः पञ्चमी बहुवचनं वा? उपप्लवेभ्यः पासि उपप्लवेभ्यः रक्षसि पञ्चमी एव That is उपप्लवेभ्यः is दुःखितः कष्टेभ्यः कष्टेभ्यः आपद्भ्यः विघ्नेभ्यः उत्पातेभ्यः कष्टेभ्यः प्रजाः आकारान्त स्त्रीलिङ्ग बहुवचनं प्रथमा विभक्ति बहुवचनं प्रजाशब्दः अत्र प्रथमा विभक्ति वा त्वम् उपप्लव so that is द्वितीया प्रजा शब्दस्य प्रथमा विभक्तिरूपाणि द्वितीया विभक्तिरूपाणि कानि? प्रजौ प्रजेभ्यः न सीता I don't no it is प्रजा प्रजे प्रजा प्रजे रमे रामः that is रामः रामां रमे रामः एव so that is द्वितीया okay प्रजाः इति प्रथमा बहुवचनमपि अस्ति द्वितीया बहुवचनमपि अस्ति जनान् जनान् and प्रजानाथ is अकारान्त प्रजानाथ शब्दमेव प्रजानाथ शब्द सम्बोधनपदम् उत्तमं प्रजानाथ is what नृपः नृप नृप हे नृप हे राजन् उत्तमं नरेश पिता पितृशब्द प्रथमा विभक्ति एकवचनं जनकः उत्तमं and then इव मरुकरन्त इव is अव्ययम् अर्थः कः? that is सदृशम् उत्तमं सदृशं साम्यं वत् पासि पासि is रक्षसि and that is पादतु द्वितीय no मध्यमपुरुष एकवचनं सत्यं पाधातुः कर्तरि प्रयोगे लट्लकारः मध्यमपुरुष एकवचनं रक्षसि अत्र क्रियापदद्वयमस्ति पासि इति एकमस्ति भवेत् इति अन्यमस्ति अस्तु भवती एव अग्रे अपि करोतु भूतानुकम्प समासकार्यं किमस्ति तत्र भूतस्य अनुकम्पा वा भूतानाम् अनुकम्पा बहुवचनं भूतेषु अनुकम्पा दया अनुकम्पा इत्युक्ते दया भूतेषु दया अनुकम्पा करुणा दया सप्तमी तत्पुरुषादि
वदन्ते महोदय हम्म। भूतेभ्यः अनुकम्पा इति भवितुमर्हति वा चतुर्थी चतुर्थेः नियमः आम्, अस्ति भूताय अनुकम्पा एवं भूताय न भूतेभ्यः चतुर्थी विषये केवलं अहं विस्मृतवान् केचन पदानि एव भवितुम् अर्हन्ति किल आं महोदय स्मरति वा आम् आम् बलि रक्ष सुख सुखहित रक्षते सुख हित रक्ष अतः प्रायः चतुर्थी तत्पुरुषः भवितुं न अर्हति अर्थरीत्या वक्तुं शक्नुमः परन्तु व्याकरणरीत्या नियमानुसारं प्रायः न भवेत् चतुर्थी बट षष्ठी is it possible no bhutana manakapal भूतेषु दया षष्ठी षष्ठी प्रायः भवितुम् अर्हति प्रायः अस्तु वदन्ते तत्ते तस्य अन्ते वा I don't know. सत्यं सत्यं तस्य अन्ते again then it is षष्ठी तत्पुरुष एव तव क्षम्यतां तव अन्ते तव अन्ते पुनः अन्ते अस्ति इति अतः तस्मिन् इति योजितव्यम् ओके अत्र किमर्थं त्वत् भवति तवन्ते तवान्ते इति किमर्थं समस्तपदं नास्ति because for asmat and yusmat we use the mat and tat satana एकवचने यदि आम् तस्मद् युष्मद् पदम् अस्ति चेत् मत् त्वत् इति समस्तपदे आगच्छति एषः नियमः and then प्रजानाथ prajanam natah that is षष्ठी तत्पुरुष सत्यं प्रजानां नाथः प्रजानाथः परन्तु अत्र संबोधने अस्ति अतः संबोधन इति अपि लेखितव्यम् षष्ठी तत्पुरुषः तावदेव उत्तमम् प्रश्नान् पृच्छतु कृपया बहूनि पदानि सन्ति परन्तु श्लोकः सुलभः एव भवेत् it is the प्रथम क्रियापदं कः भवेत् तव भवेत् तव भवेत् न तव न अत्र किञ्चित् चिन्तितव्यं तव भूतानुकम्पा चेत् इति वाक्य एकं वाक्यम् यु आर् किं वदामि आङ्ग्लभाषायां किं your kindness towards animals if your kindness yes. exists then only this cow probably will be protected so atra asti chet
अत्र अस्ति इति अध्याहृतमपि अस्ति। वाक्यभागमस्ति भूता तव भूतानुकम्पा चेत् योर् kindness if it exists। अत्र वाक्यभागमेकमस्ति। एका इयम् एका गोः स्वस्तिमती भवेत्। वाक्य द्वितीयभागमस्ति। Okay. अतः भवेत् इति नन्दिन्याः विषये अस्ति। So भवेत् then एका का भवेत् एका भवेत् किमर्थम् एका भवेत्? तत्र एका इति विशेषं वा विशेषणं वा? एकवारं पदानाम् अर्थं दर्शयामि। स्वस्तिमती इत्यस्य अर्थः कः? कुशलिनी। पुनः प्रयत्नं करोतु। अन्यरीत्या चिन्तयतु। अत्र प्रथमपादे किं वदति? यदि भवतः मनसि दया अस्ति, भूतानां कृते दया अस्ति चेत् केवलं एषा गौः एव रक्षिता भवेत् किल? प्रथमं पादं स्वीकरोतु। अतः भवेत् किं भवेत् अथवा का भवेत्? इयं गौः भवेत्। स्वस्तिमती स्वस्तिमती भवेत्। Okay. Rakshita, so Kushalini. So if you have kindness in your heart, then only this one particular cow may be protected, may be safe and sound after your maranam. Swastimati bhavet, then गौः इति गौः प्रायः स्वीकुर्मः चेत् प्रायः उत्तमं भवति। So का स्वस्तिमती भवेत्, गौः स्वस्तिमती भवेत्। कीदृशी गौः? इयं गौः एका how do you bring in that? स्वस्ति एका अत्र विशेषणमस्ति वा? एका here it is it means only that no केवलं एषा so again कीदृशी इयं एका इयं गौः विशेषणमस्ति। त्वदन्ते सप्तमी इति भवति।
अतः uh, द्रष्टव्यम्। कस्यां no no सप्तमी अस्ति चेत् कः प्रश्नः? yes no, before that we have eka kila, that is Which one? no swastimati तत्सर्वम् अभवत्। कीदृशी गौः, एका गौः, पुनः कीदृशी गौः, इयं गौः, तत्सर्वं भवेत्। त्वदन्ते, how do you bring in त्वदन्ते? If it is in Saptami Vibhakti, kada kada, kada kada स्वस्तिमती भवेत्। kada swastimati bhavet, त्वदन्ते स्वस्तिमति भवेत्। तावदेव। प्रथमपादे एतस्य भागस्य एते एव प्रश्नाः। भूतानुकम्पा तव चेत् अस्ति इति अध्याहृतं क्रियापदम्। So इयम् and एका द्वे अपि विशेषणं। विशेषण एव, गौः इत्यस्य विशेषणमेव। ओके ओके। तव भूतानुकम्पा चेत्, how do you bring in that प्रश्नः? तत्र अध्याहृतं क्रियापदमस्ति। चेत् if that is again can you get tada kada? Oh. अस्ति इति क्रियापदमस्ति, पदत्रयमेव अस्ति, भूतानुकम्पा तव चेत्। सो प्रयत्नं करोतु, भूतानुकम्पा कथं आनेतव्यम्? कीदृश no I don't get it. I couldn't. चिन्ता नास्ति। अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? Can we say ka asti? का अस्ति, समाधानं किम्? भूतानुकम्पा अस्ति। तव is kasya, can we say kasya भूतानुकम्पा अस्ति, तव भूतानुकम्पा अस्ति। चेत्, I don't know how to bring चेत्। भूतानुकम्पा चेत् का अस्ति चेत्, भूतानुकम्पा अस्ति चेत् कस्य भूतानुकम्पा? तव भूतानुकम्पा। Oh, का चेत्, okay. Oh, का चेत्, का, okay. का अस्ति चेत् भूतानुकम्पा। सो दया, if your दया exists, एवं स्वीकर्तव्यं। तव दया अस्ति चेत् केवलं धेनोः रक्षणं भवेत्, रक्षणं स्यात्। भूतानुकम्पा चेत् that is just the connecting link किल भवति? आमां, सत्यं सत्यम्। अतः एव so can't we write it as such? No. कथं Should we have questions? No. भूतानुकम्पा चेत् एव लिखितं शक्यते वा? भिन्नं वाक्यमेव। Okay. So think about it in this way. If in your mind tava, your kindness exists, then this cow
may live or cow may be protected. So exists, there exists is Kriya Padam, Kila, Angla Bhashayapi. If your kindness exists, if your kindness is, then this cow may survive, may be protected. So protected and exists or is, those are two different Kriya Padas. Of course, it's a long vakyam connected Satyameva, Parantu evam vayam prashnan pruchamah chet sulabam bhavati. Because this bhavet, it's not talking about bhutanukampa. The Simhaha evam na vadati bhavataha yadi bhutanukampa bhavet. If your kindness may or may not exist, evam na vadati. Bhavet iti nandinyaha रक्षणस्य विषये एव अस्ति. अवगतं वा? आं महोदय. अस्तु. पासि द्वितीयपादे पासि इति क्रियापदमस्ति. कथं? पासि पासि Prajanatha, that refers to Prajanatha, kila? संबोधना अस्ति द्रष्टव्यम्. Prajanatha pasi shaknoti va? No. So we don't ask any prashnas on Sambodhana Prathama Vibhakti. Okay. So, किन्तु प्रथमा विभक्ति उपप्लवेभ्यः उपप्लवेभ्यः पंचमी. आम् आम् आम्. पासि प्रथमा विभक्ति अध्याहृतमस्ति. कः पासि, त्वं पासि, किल? ओके आम् आम्, त्वं पासि. कीदृशः पासि? Why कीदृशः पासि? What does that even mean? No. See, कः? I thought pita iva पासि किल महोदय? अस्तु. पृच्छतु. I won't interrupt. क्षम्यताम्. No, Magadya, I actually प्रयत्नं करोतु. Sashat. I will tell you how I think. So first I ask a prashna on the karta. Kaha pasi. Then ditya asti chet ditya padam ditya vibhaktyam padam padasya prashnam pruchhatu punaha. प्रजाः स्त्रीलिंग द्वितीया विभक्ति बहुवचनमस्ति. किं शब्दस्य स्त्रीलिंग द्वितीया विभक्ति बहुवचन प्रश्नः कः? काके काः? काम के खावा है. काम के काः? काम पासी नो काः पासी प्रजाः पासी. काः पासी प्रजाः पासी. Then go to Panchami. Yes, प्रजा कीदृश
no. केभ्यः no. केभ्यः पासि केभ्यः पासि उपप्लवेभ्यः पासि then कीदृश उपप्लवेभ्यः सश्वत् उपप्लवेभ्यः वा it's not talking about permanent problems. Shashwat pasi, okay yam pasi. सश्वत् पासि उपप्लवेभ्यः Pita iva. So what is remaining? Pita iva. Jivan punaha. अत्र जीवन इति प्रथमविभक्त्याम् अस्ति किल? आम् आम् So tvam is also we said prathama vibhakti. Kaha pasi, tvam pasi. So is there a connection between tvam and jivan? no I don't know Jivan, alive, you. कीदृशः त्वं पुनः जीवन त्वं. okay पुनः सरि okay पुनः जीवन त्वं काः पासि विसट् प्रजाः पासि केभ्यः पासि उपप्लवेभ्यः पासि. जीवन So Shashwat, Pita, Iva. So those are the three remaining padas. Kadam pasi then Kadam pasi is it वक्तुं शक्नुमः. कथं पासि पिता इव pasi उत्तमम्. then Sashwat नित्यं Nityam. सर्वकालं. So here can get Kada Sashwat. Kada Sashwat. सत्यं. कदा पासि शश्वत् पासि अथवा कियत् कालं पासि Kiyat kalam is more appropriate. and Yes. कथं पासि as you said अथवा कः इव पासि पिता इव पासि. उत्तमं. तावदेव. सर्वेभ्यः अवगतं वा? प्रश्नाः सन्ति वा अत्र? महोदय for जीवन किं कृत्वा पासि जीवन पासि त्वं जीवन पासि इति वक्तुं शक्यते वा? किं कुर्वन् किं कुर्वन् पासि पुनः जीवन पासि वक्तुं शक्नुमः. शश्वत् जीवन पदस्य विशेषणं वा? न शश्वत् विशेषणं नास्ति. how long will you be able to protect forever इत्यर्थः. अहं चिन्तितवती शश्वत् जीवन like your entire life. एवं स्वीकृतवती वा? then it wouldn't be shashwat, right? प्रायः shashwan. No, this is not a shatru pratyaya. This is an avyayam. अस्तु. तो क्रिया विशेषणं भवति. पासि एव भवति. सत्यं. Sashwat उपप्लवेभ्यः No, it's not saying the troubles will be there forever. No. उपप्लवेभ्यः पासि Sashwat. न अवगतम्. No. Sarvada you are protecting the troubled persons. Not
troubled person. From troubles. You are Okay. protecting your Yeah, people from yes, yes, from troubles. yes. Because yes. Panchami अस्ति अत्र. अस्तु अस्तु. अन्ये प्रश्नाः सन्ति वा? अग्रे अन्वयक्रमे वदतु. No. अनुकंपा तव चेत् तव भूतानुकंपा चेत् महोदय, I don't get it. It is Bhutanukampa. It is not two different padas. I only put the hyphen to make it easy to say. भूतानुकंपा चेत् इयम् एका गौः स्वस्तिमती त्वदन्ते भवेत्. प्रजानाथ जीवन पुनः जीवन शाश्वत जीवन पुनः वा? Shashwat Pasi. We discussed that. Okay. So build it up now. Start with Kriya Padam, then add Karta, then add Karma, and then add the other padas. That might be easy. पासी त्वं प्रजाः पासी त्वं उपप्लवेभ्यः प्रजाः पासी एवं. सो एवं चिन्तयित्वा कर्तुं प्रयत्नं करोतु. जीवन पुनः उपलेभ्यः जीवन पुनः उपलेभ्यः प्रजाः जीवन पुनः प्रजाः उपप्लवेभ्यः शाश्वत पिता इव पासि. पिता इव पासि. सत्यं. हे प्रजानाथ तव भूतानुकंपा अस्ति चेत् त्वदन्ते इयम् एका गौः स्वस्तिमती भवेत्. यदि पुनः जीवन् पिता एव शश्वत् उपप्लवेभ्यः प्रजाः पासि. उत्तमम्. Shamita Mहोदय, I think I took most of the maximum of your time. No. Even when I do it, it takes 2 to 3 hours each shloka. Don't worry about it. अत्र प्रश्नाः सन्देहाः सन्ति वा? अस्तु. अत्र एकं विशेषणमस्ति. स्वस्तिमती इति पदस्य स्वस्ति अस्याः अस्ति इति मत्वर्थीय तद्धितः.
Did anybody catch that? न महोदय, अहं जस्ट चिन्तयामि तव तु प्रत्यय लिखनीयं व्याकरणंश। अस्तु, अग्रे। राजश्री महोदय, कृपया पठतु। निशम्य देवानुचरस्य वाचं मनुष्यदेव पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। पुनः एतत् पदं पठतु। धेन्वा तदध्यासितकातराक्ष्या। सम्पूर्णं श्लोकं पठतु। निशम्य देवानुचरस्य वाचं मनुष्यदेव पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। सुलभमेव श्लोकं। निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। अत्र मनुष्यदेवः, अत्र मनुष्यदेवः इत्युक्ते कस्य विषये अस्ति प्रायः? दिलीपः वाचं, कस्य वाचं? देवानुचरस्य वाचं निशम्य। निशम्य इत्युक्ते नूतनपदमस्ति। श्रुत्वा। राजा दिलीपः देवानुचरः। अत्र देवानुचरः कः? सिंहः। दिलीपः सिंहस्य वाचं श्रुत्वा पुनरपि उवाच। इदानीं दिलीपः वदति। किं वदति? धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। दयालुः इत्युक्ते दयालुः यस्य दया अस्ति। यस्य दया अस्ति। सुतरां निरताम्। अत्यन्तम्। अत्यन्तं। धेन्वा नन्दिन्या निरीक्ष्यमाणः दयालुः मनुष्यदेवः। एतत् सर्वं निरीक्ष्यमाणः दयालुः दिलीपस्य विशेषणानि सन्ति। धेन्वा निरीक्ष्यमाणः इत्युक्ते नन्दिन्या निरीक्ष्यमाणः। निरीक्ष्यमाणः इत्युक्ते ईक्षमाणः। दृष्टः। दृष्टः। नन्दिन्या दृष्टः। कीदृशी नन्दिनी? तदध्यासितकातराक्ष्या। अहं वक्ष्यामि, अग्रे वक्ष्यामि। परन्तु सिंहं द्वारा भयकम्पिता यस्या अक्षिणी अस्ति सा नन्दिन्या धेन्वा निरीक्ष्यमाणः दयालुः। So that Nandini who had very scared eyes because of the Simha. So अत्र एतत् पदम् एवं किञ्चित् कठिनमस्ति। एतत् पदं धेनोः विशेषणम् अस्ति। अस्तु, इदानीं सामान्यार्थः अवगतं वा? किम् अस्ति? भवत्याः शब्दे वदतु। शब्देषु पदेषु
नन्दिन्याः भय भयपीडितनन्दिन्या दृष्ट दयालु राजा दिलीपः देवानुचरः सिंहस्य वाक्यं श्रुत्वा पुनः उवाच। ओ उत्तमं, बहु उत्तमं। कृपया पठतु। तदनन्तरं सिंहस्य वाक्यं श्रुत्वा दिलीपः भीतया नन्दिन्या वीक्षमाणः अत्यन्तं दयापूर्णः सन् पुनः उक्तवान्। अत्र दिलीपः विशेष्यमस्ति, अतः अत्र स्थापयामि। प्रथमं विशेषणं, तदनन्तरं विशेष्यम्। अवगतं किल सामान्यार्थः? तदनन्तरं सिंहस्य वाक्यं श्रुत्वा भीतया नन्दिन्या वीक्षमाणः दिलीपः। अस्तु, सर्वेभ्यः अवगतं वा? अस्तु, पदविच्छेदं करोतु कृपया। निशम्य देवानुचरस्य एकमेव पदं वाचं मनुष्यदेवः पुनरपि उवाच धेन्वा तत् अध्यासित कातराक्ष्या निरीक्षमाणः सुतरां दयालुः। उत्तमं। निशम्य देव अनुचरस्य वाचं मनुष्यदेवः पुनः अपि उवाच धेन्वा तद् अध्यासित कातर अक्ष्या निरीक्षमाणः सुतरां दयालुः। अत्र केवलम् एतत् पदमेव किञ्चित् क्लिष्टमस्ति, भिन्नं तु सुलभमेव किल? सन्धि विच्छेदं करोतु। देवानुचरस्य सवर्णदीर्घसन्धि देव अनुचरस्य वाचं मनुष्यदेवः अनुस्वारसन्धिः मनुष्यदेवः पुनरपि उवाच पुनः अपि विसर्गरेफादेशः अप्युवाच यणसन्धि धेन्वा तत् अध्यसित जष्ट्वम् अध्यासित कातरक्ष्य सवर्णदीर्घसन्धि निरीक्ष्यमाणः सुतरां दयालु। अस्तु, लेखने अत्र सन्धिद्वयं नास्ति, परन्तु उच्चारणे सन्धिद्वयम् अस्ति। मनुष्यदेवः पुनः कीदृशः सन्धिः? उपध्मानीयः। अनन्तरं निरीक्षमाणः सुतराम् सकारादेशं। सत्यं, केवलं वचने अस्ति, लेखने नास्ति। अत्र मनुष्यदेवः पुनः उपध्मानीयः पुनः निरीक्षमाणः सुतराम् सकारादेशः। अस्तु, निशम्य व्यपन्तम् अव्ययं श्रुत्वा शं सत्यं, नी उपसर्ग शं सत्यं। श्रुत्वा देव अनुचरस्य अकारान्त पुल्लिंग देव अनुचर शब्दः षष्ठी एकवचनं देव अनुचरस्य इत्युक्ते सिंहस्य। उत्तमं। शिवकिङ्करस्य कुम्भोदरस्य
सिंहस्य एव, परन्तु अत्र अनुचरः अस्ति, देवस्य अनुचरः अस्ति, अतः एव शिवकिङ्करस्य इति लिखितमस्ति। वाक् वाचं वाच चकारांत शब्द चकारांत पुल्लिंग वाक् शब्द द्वितीया एकवचनं वाचं स्त्रीलिङ्गमस्ति, चकारान्तमेव। वाच् इति स्त्रीलिङ्गपदमस्ति। वाक् इति प्रथम एकवचन पदमस्ति। वाक् वाचौ वाचः वाचौ वाचौ वाचा। सत्यं सत्यं सत्यं। मनुष्यदेवः अकारान्त पुल्लिंग मनुष्यदेव शब्दः प्रथम एकवचनं मनुष्यदेवः दिलीपः। सत्यं। पुनः अव्ययं भूयः अपि अव्ययम् उवाच उवाच वच् धातोः लिट् लकार प्रथमपुरुष एकवचनम् इति मन्ये। अर्थः कः? उक्तवान्। सत्यं। वच् धातोः लिट् लकार परस्मै कर्तरी प्रथम पुरुष एकवचनं। सत्यं। धेन्वा उकारांत स्त्रीलिंग धेनु शब्दः तृतीया एकवचनं नन्दिन्या। सत्यं। गवा गो इति यदि वयं स्वीकुर्मः चेत् तस्य तृतीया एकवचनरूपमस्ति गवा। गवा गवे चतुर्थी। अस्तु। तद् अध्यसित कातराक्ष्या। अध्यासित इत्युक्ते अध्यासित अध्ययनम्। असीत न महोदय न जानामि। यस्य उपरि किमपि स्थितमस्ति। आधिपत्यमपि स्वीकर्तुं शक्नुमः। सत्यम्। आधिपत्यम् अर्थम् अस्ति आक्रान्तम् आक्रमणम् अधिष्ठितं। सत्यम्। आस् इति धातुः अस्ति, प्रथमं निच् प्रयोगः, तदनन्तरं त प्रत्ययः। लिटरल मीनिंग यस्य उपरि कोऽपि तिष्ठवान् स्थितवान् उपस्थितवान् एवम् अस्ति। on whom one who is sat upon इत्यर्थः लिटरल मीनिंग। परन्तु यथा हर्षा महोदयया उक्तम् अधिकृतम् इति अर्थः। one who has been occupied इत्यर्थः। एतत् पूर्ण शब्दस्य अर्थं वा? न केवलम् अध्यासितम् इत्यस्य अर्थः। अध्याहारं सदृशं किल? अध्याहारम् अध्यसितं। अध्याहारं न something similar I am अध्याहारम् इत्युक्ते like your asti like in that. अध्याहृतं वदति वा? अत्र अध्याहृतं किम् अस्ति? No, I am saying the word adhyasitam is similar to सत्यं। कातर इत्युक्ते जानाति वा कोऽपि? भीतः भयभीतः धीर। कातर इति विशेषणमस्ति, अतः त्रिषु लिङ्गेषु अस्ति। कातरः कातरा कातरम्। अत्र नन्दिन्याः विषये अस्ति, अतः भीता अधीरा। यस्य धीरत्वं नास्ति, धीरत्वं गच्छति निर्गच्छति।
अक्ष्या अक्ष्या इत्युक्ते नेत्रं नेत्रेभ्यां द्विवचनं तृतीया विभक्ति किल अक्ष्या तृतीया विभक्ति नेत्राभ्यां नेत्राभ्यां सत्यं सम्पूर्णपदस्य अर्थः एवम् अस्ति या नन्दिनी यस्याः अक्षिणी सिंहस्य आक्रमणेन भयभीते अस्ति सो अध्यासितम् अत्र अधिष्ठितम् so the Nandini on whom the Nandini that has been sat upon by the lion or that's the literal meaning who has been attacked so पूर्वस्मिन् श्लोके अस्ति किल नन्दिन्याः उपरि एव सः तिष्ठति सिंहः literally also he sits upon her occupying her आक्रमणं कृत्वा so adhyasitam ityukte that which has been sat upon tad adhyasitam tasya adhyasitam simhasya adhyasitam so the occupation done of occupation of the simha so by that katara अक्षिणी अस्ति यस्याः सा नंदिनी so the Nandini's eyes, 2 eyes were bhayabhita because she has been occupied or sat upon by the lion. That Nandini whose eyes are fearful and then Tritiya Vibhakti. Can you repeat that? Adhyasitam ityukte sat upon iti swikarotu. Occupied iti swikarotu. Tad adhyasitam ityukte tasya simhasya adhyasitam. Occupy that which has been is that simha's occupation, simha's dominion, that object which has been dominated by the simha. Because of that, tadadhyasitena katare, because of that occupation, those 2 things that are fearful. What are those 2 things? The 2 eyes of the Nandini. So prathamam adhyasitam ityasya artham chintayatu. Tad adhyasitam tasya adhyasitam simhasya adhyasitam. So simha's occupation, that which has been occupied by the simha. Who is that Nandini? Katara. What is Katara? Katara is bhayabhita. Parantu atra bhayabhita, is it talking about the whole thing of Nandini? No. Atra agre akshini iti asti. So the eyes of Nandini which are fearful by the occupation by the simha. Astu Mahodaya. So atra akshi, it's not talking about the akshi, it's not talking about the bhaya, it's not talking kevalam about the simha and the adhyasita. Ataha कीदृशं पदमस्ति बहुव्रीहि पदमस्ति सत्यं या नन्दिनी यस्याः अक्षिणी सिंहस्य आक्रमणेन भयभीते अस्ति इत्यर्थः and then taya अन्ते अक्ष्या अस्ति अतः तया so taya nirikshamanah by that Nandini the looked at
Dilipa, Nirikshamaanaha, he who is looked at. He who is looked at by Nandini, whose eyes are fearful by the occupation by the lion. Evam arthaha. अस्तु महोदय। किञ्चित् कष्टम् अस्ति, अहम् अङ्गीकरोमि। यदि प्रश्नाः सन्ति चेत् पृच्छन्तु, अहं प्रयत्नं करोमि पुनः वक्तुम्। Bhanu Mahodaya, I thought Katara Adhyasita, this Bhayam is like sitting on the head of the cow. Can we take it that way? No. Evam na. So, the Katara is referring to the Akshi, the Akshini. So why the eyes fearful? Because the Simha is has occupied Nandini or sitting on top of Nandini. Tasyaha bhayam, Nandinyaha bhayam Akshini dwara pradarshayati. So it's not, the whole body is not Katara. The whole body is, the Kalidasa is not saying the whole body is fearful. The fear is being displayed in her two eyes. So that type of Nandini, by her, he who is looked at, Nirikshamanaha Dilipaha, Uktavan, Uvacha. Avagatam? अस्तु महोदय। Agre. आक्रमणेन त्रस्तनेत्रया Ah. निरीक्षमाणः शत्रुप्रत्ययं नी उपसर्गं ईक्ष्यमाणः ई धातु निरीक्ष्यमाणः ईक्षते प्रथमा एकवचनं भवति प्रातिपदिकम् अकारान्त पुल्लिङ्ग निरीक्ष्यमाण शब्दः प्रथमा एकवचनं सत्यम्। तत्र किञ्चित् भिन्नमस्ति। शत्रुः शानच् कर्मणि शानच् अस्ति अत्र। अस्तु। ईक्ष् धातोः निर् इति उपसर्गः अस्ति, कर्मणि शानच् अस्ति। प्रथमा एकवचनं यथा भवत्या उक्तं। वीक्षमाणः, he who is looked at. सुतरां दयालुः अत्यन्तम् इत्यर्थः सुतराम् इत्यस्य। अत्यन्तं दयालुः, सुतरां दयालुः, अव्ययं वा? अव्ययम्, सत्यम्, अव्ययम्, अत्यन्तं दयालुः उकारान्त पुल्लिङ्ग दयालु शब्द प्रथमा एकवचनं। सत्यं, करुणामयः। अस्तु, अग्रे देवानुचरस्य। देवस्य अनुचरः तस्य षष्ठी तत्पुरुष। वाचं मनुष्य देवः, मनुष्यः देवः इव, मनुष्यः देव एव, मनुष्य एव देवः, मनुष्यः देव इव, देव इव मनुष्यः देवः इव उत्तरपद एवं वक्तुं शक्नुमः। मनुष्याणां देवः इत्यपि शक्यते। ओ मनुष्याणां षष्ठी तत्पुरुष। अत्र मनुष्यः देवः इव राजा
मनुष्यः अस्ति सः देव इव अस्ति उपमान उत्तरपदकर्मधारे अपि वक्तुं शक्यते मनुष्याणां देवः ओ अस्तु अस्तु तद् अध्यासित तराक्ष्या प्रथमं तद् अध्यासित इति करोतु तस्य अध्यासित तद् अध्यासित कीदृशः समासः षष्ठी तत्पुरुष सत्यं तस्य अध्यासितं तदध्यासितं षष्ठी तत्पुरुष अत्र कातर अस्ति कातर भयभीत कातर अक्ष्या कातरा कातरया न का कर्मधारय कातर अक्ष्या कातरा कातरे अक्षि अक्षिणीया अक्षि अक्षिणी अक्षीणी नपुंसकलिंगम कातरं कातरे कातरे अक्षिणी कर्मधारय कातरम अक्षी कातरे अक्षिणी if you want to say karmadharaya katere akshini two eyes because it is two eyes तो भयभीति अस्ति अतः पंचमी तत्पुरुष अपि वक्तुं शक्यते वा no I think tatra bhaya उत्तरपदे भवति and there it has to be specific padas right so एकक्षणं अत्र अक्ष्या इति तस्य विभक्तिः का विभक्तिः तृतीया एकवचनं तृतीया एकवचनं so let's discard the तृतीया part प्रथमा विभक्त्यां किं भवति तदध्यासित कातर अक्षी अक्षी like मीनाक्षी जलजाक्षी एवं तदध्यासित कातराक्षी तया so तदध्यासित कातराक्षी so we are not talking about the akshi akshini we are not talking about the eyes so बहुव्रीहि इति भवत्या उक्तम् किल आं महोदय तद् अध्यासितं कातराक्षी यस्याः सा यस्याः कातराक्षी तद् अध्यासितं सा एवं प्रायः कर्तुं शक्यते तथापि कर्तुं शक्यते किञ्चित् भिन्नं रीत्यापि कर्तुं शक्यते तस्य अध्यासितं यथा भवत्या उक्तं तदध्यासितं तदनन्तरं तदध्यासितेन कातरे तदध्यासित कातरे so beta due to being occupied the fear due to being occupied अत्र कातरे द्वितीया विभक्त्यां किमर्थम् अस्ति इत्युक्ते अक्षिणी अग्रे अक्षिणी अस्ति अतः तदनन्तरं तदध्यासित कातरे अक्षिणी यस्याः सा तदध्यासित कातराक्षी अक्ष्या अस्ति चेत् तया इति अन्ते योजितव्यम् यथा भवत्या उक्तं तथापि कर्तुं शक्यते कातरे अक्षिणी कातराक्षिणी तदध्यासितेन कातराक्षिणी यस्याः सा so that's how you said it right महोदय यस्याः कातराक्षिणी तद् अध्यासितं न तदध्यासितेन कातराक्षिणी यस्याः सा तद् अध्यासितं कातराक्षिणी no I was telling the other way the meaning the way I understand अर्थरीत्या सत्यं
अवगतं वा एवं? क्षम्यतां महोदय, कातर कातरे अक्षिणी इस् विशेषणपूर्वपदं भवति वा? कुत्र कुत्र? कातरे अक्षिणी। कातरे अक्षिणी अस्तु, विशेषणपूर्वपदकर्मधारया। अहम् एवं चिन्तयामि. So that's what Rajeshri Mahodaya said, right? Tadadhyasitam, she did it first, and then Katare Akshini, and then she said Tadadhyasitena Katarakshini Yasyaha Sa. I think that's the way she said it. तथा अपि कर्तुं शक्यते, सत्यम्। अहं लेखिष्यामि, अग्रे अनन्तरं लेखिष्यामि अत्र। धन्यवादः। झटिति प्रश्नान् पृच्छतु, इट्स् वेरी ईज़ी। कः उवाच मनुष्यदेवः उवाच कीदृशः मनुष्यदेवः दयालुः मनुष्यदेवः पुनः कीदृशः मनुष्य दयालुः निरीक्ष्यमाणः दयालुः केन निरीक्ष्यमाण दयालुः देन्वा निरीक्ष्यमाण दयालुः कया कया निरीक्ष्यमाण दयालुः देन्वा निरीक्ष्यमाण दयालुः कीदृश्या देन्वा निरीक्ष्यमाण दयालुः तदध्यासित कातराक्ष्या देन्वा दयालुः देवानु किम् अव्ययं निशम्य किं कृत्वा उवाच निशम्य उवाच कस्य किं श्रुत्वा उवाच निशम्य उवाच कीदृशं have to bring in वाचं निशम्य उवाच किं कृत्वा उवाच निशम्य उवाच कीदृशं किं निशम्य उवाच वाचं निशम्य उवाच किं निशम्य वाचं निशम्य कीदृशं वाचं सुतरां न सुतराम् इस् कस्य वाचं निशम्य देवानुचरस्य वाचं निशम्य सुतराम् अत्यन्तं दयालुः उवाच दयालुः कीदृशः that will go in the first कीदृशः दयालुः सुतरां दयालुः तावदेव उत्तमम्। कः उवाच मनुष्यदेवः उवाच कीदृशः मनुष्यदेवः सुतरां दयालुः। सो अत्र पश्यतु, इन् कमलं we are bringing sometimes two padas in the उत्तरं, परन्तु एवमेव कर्तुम् इति न, केवलं दयालुः कीदृशः दयालुः सुतरां दयालुः इत्यपि वक्तुं शक्नुमः। पुनः कीदृशः मनुष्यदेवः निरीक्षमाणः कया निरीक्षमाणः धेन्वा कीदृश्या धेन्वा तदध्यासित कातराक्ष्या किं कृत्वा उवाच निशम्य उवाच किं निशम्य वाचं कस्य वाचं देवानुचरस्य। देन् पुनरपि एतत् वयं न कृतं, कथम् उवाच पुनरपि उवाच अथवा कदा उवाच पुनरपि उवाच। अन्वयक्रमं वदतु। मनुष्यदेवः
मनुष्यदेव न मनुष्यदेवः उवाच मनुष्यदेवः सुतरां दयालुः तदध्यासितकातर अक्ष्या धेन्वा निरीक्ष्यमाणः दयालुः पुनरपि देवानुचरस्य वाचं निशम्य पुनरपि उवाच। उत्तमम्। देवानुचरस्य वाचं निशम्य तदध्यासित कातराक्ष्या धेन्वा निरीक्षमाणः मनुष्यदेवः सुतरां दयालुः पुनरपि उवाच। उत्तमम्। अत्र महोदय, दयालु इस् सनादि प्रत्यय, दया इच्छुकः। एवं वा? अहं न जानामि। No, just I'm thinking. न, अहं न जानामि, पश्यामः। तद्धिता दया अस्य अस्ति। दया अस्य अस्ति दयालुः प्रायः। दया आलुच् प्रत्यय। आलुच् प्रत्यय अस्ति। I don't know what आलुच् प्रत्यय. So I think it will add the alu at the end. धन्यवाद। आलु, कृपालु एवं। आलुच् प्रत्यय अस्ति। अस्तु, श्लोकम् अवगतं किल? प्रश्नाः सन्ति वा? सुलभमेव किल? एक्सेप्ट् फॉर that one पद। एकवारं चिन्तयतु, पुनः तस्य विषये आगच्छति मनसि। अस्तु, मङ्गलश्लोकं कृत्वा समापयामः। सुधा महोदय, मङ्गलश्लोकं वदतु कृपया। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। सर्वेभ्यः धन्यवादः।